राम जय जय राम। श्री गणेशाय नमः। श्री गुरुभ्यो नमः। श्री सरस्वत्यै नमः। संस्कृतकथा। चतुरः गणेशः। माता च पार्वती देवी, पिता देवो महेश्वरः, बान्धवाः शिवभक्ताश्च, स्वदेशो भुवनत्रयम्। शिवः कैलासपर्वते वसति। तस्य पत्नी पार्वती। शिवस्य पुत्रौ गणेशः षण्मुखः च। एकदा नारदः कैलासपर्वतम् आगच्छति। शिवाय एकम् अपूर्वं फलं ददाति। शिवः चिन्तयति, मम द्वौ पुत्रौ, परन्तु एकमेव फलम् अस्ति, किं करोमि इति। अन्ते सः एकां परीक्षां करोति। पुत्रौ आह्वयति, वदति च, अधुना एका स्पर्धा भवति। यः अस्य लोकस्य प्रदक्षिणम् आदौ समापयति, तस्मै एतत् अपूर्वं फलं ददामि इति। सन्तुष्टः सुब्रह्मण्यः स्वस्य वाहनं मयूरम् आरोहति। लोकस्य प्रदक्षिणार्थं गच्छति। किन्तु गणेशः स्थूलः बालः। तस्य वाहनं मूषकः। सः अतीव लघुप्राणिः। मूषकः मन्दं चलति। गणेशः क्षणं चिन्तयति। जनकं पृच्छति च, जनक, लोकात् श्रेष्ठतरः कः इति। शिवः वदति, मातापिता च इति। तदा सन्तुष्टः गणेश मातापितृप्रदक्षिणम् एव लोकप्रदक्षिणमिति भावयति। प्रदक्षिणं करोति। शिवः चतुराय गणेशाय एव फलं ददाति। चतुरः गणेशः खलु। धन्यास्मि। स्वस्ति।